सर्वेभ्यः भाषापाकः तृतीयः इत्यस्य अद्य सप्तमः पाठः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः सप्तविंशत्यधिकद्विशततमः पाठः द्वन्द्वम् इति नपुंसकलिङ्गशब्दस्य भिन्नान् अर्थान् स्पष्टीकरोति। तत्र भिन्नेषु कोशेषु द्वन्द्वम् इति शब्दस्य बहवः अर्थाः भिन्नैः प्रकारैः उक्ताः लभ्यन्ते। मेदिनीकोशे निर्देशः अस्ति द्वन्द्वं रहस्ये कलहे तथा मिथुनयुग्मयोः। अमरकोशे द्वन्द्वं कलहयुग्मयोः इति अर्थद्वयं दत्तं दृश्यते। वैजयन्तीकोशे द्वन्द्वं युग्महिमोष्णादि मिथुनं कलहो रहः। रहः इत्युक्ते रहस्यम् इत्येव अर्थः। अनेन प्रकारेण सामान्यरूपेण रहस्यं नो चेत् कलहः नो चेत् मिथुनं नो चेत् युग्मम् युग्मम् इत्युक्ते द पेयर ऑफ कॉन्फ्लिक्टिंग एंटिटीज सुख दुःखं हिम उष्णम् इत्येतस्य युग्म इत्यनेन निर्देशः क्रियते। एतेषु सर्वेषु अपि अर्थेषु द्वन्द्वम् इति नपुंसकलिङ्गशब्दः प्रयुक्तः दृश्यते। तत्र क्रमेण प्रत्येकम् अर्थं स्वीकृत्य तस्य विषये एकमेकम् उदाहरणं पश्यामः। रहस्यम् इत्यस्मिन् अर्थे सिद्धान्तकौमुद्यामपि तत्र रहस्यं द्वन्द्वशब्दस्य वाच्यम् अनेन प्रकारेण अयम् अर्थः स्पष्टीकृतः अस्ति। अत्र कः आशयः वर्तते इति चेत् द्वौ द्वौ भूत्वा मन्त्रयेते तत् रहस्यं भवति। यत्र कश्चन विषयः द्वयोः जनयोः मध्ये एव अस्ति तत्र तस्य रहस्यम् इति नाम्ना निर्देशः भवितुम् अर्हति। यस्मिन् समये अन्यः तृतीयः मनुष्यः तस्य विषयस्य ज्ञानं प्राप्नोति तत्र सः विषयः रहस्यम् इति वक्तुं न शक्यते। अतः आङ्ग्लभाषायामपि वदामः when a news is restricted to say 4 years it is a secret. As soon as it goes to 2 more years, as soon as 6 years come to know, it's no more a secret. अतः द्वौ द्वौ भूत्वा मन्त्रयेते तत् रहस्यं भवति इति तत्र निर्देशः कौमुद्यां कृतः अस्ति। प्रक्रिया सर्वस्वम् अस्मिन् ग्रन्थे अस्मिन्नेव अर्थे द्वन्द्व इति शब्दस्य कथञ्चित् सिद्धिः अपि दीयते। रहस्ये वाच्ये मर्यादादिषु वा विषयेषु द्विशब्दस्य द्विरुक्त्या द्वि द्वि. So this is exactly the same meaning. एकस्य मनुष्यस्य कर्णद्वयं द्वयोः मनुष्ययोः चत्वारः कर्णाः. अतः द्विशब्दस्य द्विरुक्तिः something that is known only to the 4 years. द्विशब्दस्य द्विरुक्त्या द्वि प्लस द्वि इति स्थिते द्वन्द्व इति शब्दः कथञ्चित् निपात्यते। अतः पूर्वपदस्य अम्भावः समस्तपदस्य अकारादेशः नपुंसकलिङ्गं सर्वमपि अत्र निपात्यते। अनेन द्वन्द्वम् इति नपुंसकलिङ्गशब्दः सिद्ध्यति। अत्र अयम् आशयः अस्ति। द्वितीयः अर्थः कलहः। कलहार्थे आर्ग्युमेंट फाइट अस्मिन् अर्थे अपि द्वन्द्व इति शब्दः प्रयुक्तः दृश्यते। हितोपदेशेकं सुभाषितमस्ति विना हेतुम् अपि द्वन्द्वम् एतत् मूर्खस्य लक्षणम्। सरलः अर्थः। महाभारते अस्मिन्नेव सन्दर्भे अन्यः श्लोकः दृश्यते द्वन्द्वयुद्धं च पार्थेन कर्तुम् इच्छाम्यहं प्रभो। तत्र द्वन्द्वयुद्ध इत्यस्य सामान्यरूपेण अर्थः कलहस्य युद्धम् इति कृतः अस्ति। तृतीयः अर्थः मिथुनम् अ कपल अ पेयर इत्यस्मिन् अर्थे रघुवंशे मृगद्वन्द्वेषु पश्यन्तौ
So a pair of mrugas, deers. अनेन प्रकारेण मिथुनार्थे अयं शब्दः रघुवंशे प्रयुक्तः दृश्यते. युग्मम् इत्युक्ते टू ऑपोजिट थिंग्स, शीतोष्णं नो चेत् हिमोष्णं नो चेत् सुखदुःखम्. अस्मिन् सन्दर्भे माघेन अस्य शब्दस्य प्रयोगः कृतः अस्ति. न द्वन्द्वदुःखमिह किञ्चिद् अकिञ्चनोऽपि. द्वन्द्वं दुःखं न जनयति. द्वन्द्वेन मनसि दुःखस्य निर्माणं न भवति इति आशयः. किञ्चित् आनन्ददायी भवति तेनापि दुःखं न भवति, किञ्चित् क्लेशदायी वर्तते तेनापि दुःखं न भवति इति आशयः. एतान् सर्वान् अपि अर्थान् विहाय दुर्गः इत्यस्मिन् अर्थे अपि द्वन्द्व इति शब्दः कुत्रचित् प्रयुक्तः दृश्यते. फोर्ट इति अर्थः. राज्ञो बलं न हि बलं द्वन्द्वमेव बलं बलम्. The real power of a king is understood by the number or the quality of the forts that the king owns. Radnyo balam nahi balam dvandvameva balam balam. Ati alpa balavan raja sthiraha dvandva balat bhavet. यदि सः अल्पबलवान् अस्ति तथापि तस्य सकाशे बहूनि द्वन्द्वानि सन्ति. If he has many forts, तत्र सः बलवान् राजा इति अवश्यं ज्ञातव्यम् इति अस्य आशयः. अनेन प्रकारेण एतेषु सर्वेषु अपि अर्थेषु द्वन्द्वम् इति नपुंसकलिङ्गः शब्दः भाषायां प्रयुक्तः दृश्यते. अन्ते एकः एव निर्देशः. द्वन्द्वः इति पुल्लिङ्गः शब्दः अपि अस्ति. तस्य अत्र अस्माभिः चिन्तनं न कृतम्. एतत् सर्वं चिन्तनं द्वन्द्वम् इति नपुंसकलिङ्गस्य शब्दस्य विषये आसीत्. द्वन्द्वः इति पुल्लिङ्गः शब्दः सर्वैः अपि ज्ञायते. समासस्य एकः भेदः, समासस्य भेदरूपेण प्रयुक्तः अयं शब्दः पुल्लिङ्गे प्रयुज्यते, न हि नपुंसकलिङ्गे. अनेन प्रकारेण अत्र अस्मिन् पाठे द्वन्द्वम् इति नपुंसकलिङ्गवाचि शब्दस्य भिन्नाः अर्थाः तथा च उदाहरणानि पाठितानि सन्ति. अत्रैव भवतां पुस्तके विद्यमानः 27,200तमः पाठः समाप्तः. भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 28,200तमः पाठः प्रमाणम् इति शब्दस्य भिन्नान् अर्थान् सोदाहरणं स्पष्टीकरोति. तत्र प्रमाणम् इति शब्दस्य कोशेषु अपि बहवः अर्थाः दत्ताः दृश्यन्ते. प्रमाणं हेतुमर्यादा शास्त्रे यत्ता प्रमातृषु इति अमरकोशे निर्देशः अस्ति. प्रमाणं नित्यमर्यादा शास्त्रेषु सत्यवादिनी यत्तायाञ्च हेतौ च क्लीबैकत्वे प्रमातरी इति मेदिनीकोशे निर्देशः अस्ति. अतः प्रमाणम् इत्युक्ते हेतुः, प्रयोजनं, कारणं, मर्यादा, लिमिट, शास्त्रे यत्ता, a fixed measure of something, pramatrishu, even the measurer, the one who measures, इत्येतेषु अर्थेषु अयं शब्दः प्रयुज्यते. सत्यवादिनी, a proof, benchmark, अस्मिन् अर्थे अपि प्रमाण इति शब्दः प्रयुक्तः दृश्यते. अस्य शब्दस्य सिद्धिः कथं भवति इति चेत् प्र उपसर्गपूर्वकः माङ् इति धातुः तृतीयगणस्य धातुः अस्ति. माङ् माने, टू मेजर इति मुख्यः अर्थः. अस्मात् धातोः ल्युट् इति प्रत्यये कृते प्रमाण इति शब्दः सिद्ध्यति. अयं ल्युट् प्रत्ययः अत्र भिन्नेषु अर्थेषु भिन्नेषु सन्दर्भेषु भवितुम् अर्हति. तेभ्यः मुख्यरूपेण त्रयः सन्दर्भाः, त्रयः अर्थाः अस्माकं पुस्तके विस्तरेण चर्चिताः वर्तन्ते. क्रमेण पश्यामः. सर्वप्रथमं तु
ल्युट् इति प्रत्ययः भावे प्रयुज्यते। ल्युट् च इति सूत्रम्, अनेन सूत्रेण भावे ल्युट् प्रत्यये कृते प्रमाणम् इति नपुंसकलिङ्गशब्दः सिद्ध्यति। ल्युट् प्रत्ययेन सामान्यरूपेण भावार्थे नपुंसकलिङ्गवाचकाः शब्दाः एव सिद्ध्यन्ति। लेखनं, पठनं, हसनं, जल्पनं, क्रीडनम्। अनेनैव प्रकारेण प्रमाणम् इति ल्युट् प्रत्ययान्तः नपुंसकलिङ्गशब्दः सिद्ध्यति। इयत्ता फिक्स्ड मेजर, कारणं, सत्यवादी, that is basically the evidence, proof, एतेषु सर्वेषु अर्थेषु यः प्रमाणशब्दः प्रयुज्यते सः नपुंसकलिङ्गे अस्ति, तस्य सिद्धिः अपि ल्युट् च इति सूत्रेण दीयते। कृत्यल्युटो बहुलम् इति सूत्रेण कर्तरि अपि ल्युट् प्रत्ययः भवितुम् अर्हति। सामान्यरूपेण तु ल्युट् प्रत्ययः भावे एव विधीयते, परन्तु तत्र कृत्यल्युटो बहुलम् इति सूत्रमस्ति। कुत्रचित् ल्युट् प्रत्ययः कर्तरि अपि भवितुम् अर्हति इति आशयः। इत्युक्ते ल्युट् प्रत्ययस्य प्रयोगेण, ल्युट् प्रत्ययस्य योजनेन तस्याः क्रियायाः कर्ता निर्दिश्यते इति आशयः। अतः प्र प्लस् माङ् प्लस् ल्युट् इत्यत्र कर्तृर्थे ल्युट् प्रत्यये कृते प्रमाण इति यः शब्दः सिद्ध्यति सः माङ् इत्यस्य कर्ता, द मेजरर् इत्यस्मिन् अर्थे प्रयुज्यते। अस्मिन् सन्दर्भे मेजरर् इत्युक्ते ज्ञानी, नोअर्, प्रमाता इति आशयः। इदानीम् अत्र कर्ता पुल्लिङ्गे अपि भवितुम् अर्हति, स्त्रीलिङ्गे अपि, नपुंसकलिङ्गे अपि। अतः अत्र त्रिषु लिङ्गेषु रूपाणि सम्भवन्ति। प्रमाणः इति पुल्लिङ्गे, प्रमाणी इति स्त्रीलिङ्गे, प्रमाणम् इति नपुंसकलिङ्गे। तत्र ल्युट् प्रत्ययस्य प्रयोगः तृतीयेन केनचित् प्रकारेण अपि भवितुम् अर्हति। करणाधिकरणयोश्च इति सूत्रेण करणे ल्युट् प्रत्ययः भवितुम् अर्हति। कस्याश्चित् क्रियायाः साधनरूपेण, करण इस् इन्स्ट्रुमेण्ट्, साधन इत्यस्मिन् अर्थे अपि ल्युट् इति प्रत्ययः करणाधिकरणयोश्च इति सूत्रेण दीयते। अतः अत्र माङ् इति क्रियायाः टु मेजर् इति यद्यपि सामान्यः अर्थः अस्ति, तथापि मेजर् इत्युक्ते ज्ञानप्राप्तिः इति अत्र अस्मिन् सन्दर्भे अस्य धातोः अर्थः स्वीक्रियते। अतः तस्य साधनं, ज्ञानप्राप्तेः साधनं, इन्स्ट्रुमेण्ट् आफ् नॉलेज् इत्यस्मिन् अर्थे अपि प्रमाण इति शब्दः स्वीक्रियते। प्रमीयते अनेन इति, येन साधनेन ज्ञानं प्राप्यते, अथवा प्रमाता, द मेजरर इत्युक्ते ज्ञानी, येन साधनेन अर्थं प्रमिनोति। कुत्रचित् प्रमिणोति इति आर्षप्रयोगः अपि अस्ति, परन्तु शुद्धरूपं प्रमिनोति इति। प्रमिनोति तत् प्रमाणम्। अनेन प्रकारेण अत्र करणे प्रमाणम् इति शब्दः सिद्ध्यति। एवं भावे प्रमाणम् इति शब्दः, कर्तरि प्रमाणः, प्रमाणी, नो चेत् प्रमाणम् इति शब्दाः, तथा च करणे पुनरेकवारं प्रमाणम् इति शब्दः। एवं सः एव शब्दः त्रिषु भिन्नेषु अर्थेषु अत्र अस्माकं पुस्तके दर्शितः अस्ति। तत्र प्रत्येकम् अर्थं, प्रत्येकं सन्दर्भं स्वीकृत्य एकमेकम् उदाहरणं पश्यामः। प्रमाण इति शब्दः करणे, the third column that we saw just now, अस्मिन् अर्थे विष्णुसहस्रनाम्नि प्रयुक्तः दृश्यते। प्रमाणं प्राणनिलयः, प्राणभृत् प्राणजीवनः। विष्णोः सहस्रं नामानि यानि सन्ति, तेषु एकं नाम प्रमाणम् इति अत्र करणे व्युत्पत्तिः स्वीक्रियते। Lord Vishnu is considered as an instrument of obtaining the divine knowledge. प्रमीयते अनेन, अनेन इत्युक्ते साधनेन, प्रमीयते अनेन निस्संशयं वेदरहस्यं परमार्थप्रत्यायकतया इति अत्र व्युत्पत्तिः दीयते।
भगवतः विष्णोः भक्ताः तं विष्णुं साधनरूपेण स्वीकृत्य सर्वस्यपि वेदस्य रहस्यं निस्संशयं ज्ञातुम् अर्हन्ति, ज्ञातुं शक्नुवन्ति इति आशयः। अनेन प्रकारेण प्रमाणम् इति शब्दः अत्र करणे स्वीकृतः अस्ति। परमार्थत्रयीसारप्रत्यायकतया स्वयं प्रमाणम् इति विख्यातः सप्तार्णो मनुरुत्तमः इति अपि काचित् पङ्क्तिः अस्मिन् सन्दर्भे प्रसिद्धा वर्तते। भावे अर्थे, द फर्स्ट ऑफ द थ्री कॉलम्स, भावे अर्थे प्रमाणम् इति शब्दः तत्र वेदाः प्रमाणम् इति प्रसिद्धे वाक्ये प्रयुक्तः दृश्यते। अत्र प्रूफ, ट्रुथ, एविडेंस इत्यस्मिन् अर्थे अयं शब्दः प्रयुक्तः अस्ति। तत्र वेदाः प्रमाणम् इत्युक्ते वेदाः इत्येव सत्यं वदन्ति, वेदा इट्सेल्फ इज अ ट्रुथ इति आशयः। अत्रापि भावे प्रयोगः, अतः नपुंसकलिङ्गे एव प्रयोगः क्रियते। तत्र वेदाः प्रमाणः इति न उच्यते, अपितु तत्र वेदाः प्रमाणम् इति उच्यते। वेदशब्दः पुल्लिङ्गे अस्ति, तथापि प्रमाणशब्दः नित्यं नपुंसकलिङ्गे एव प्रयोक्तव्यः। किञ्च अत्र तत्र वेदाः प्रमाणानि इति अपि भवितुमर्हति। तत्र अस्माकं विवक्षा, अस्माकं चिन्तनं किमस्ति तद्दृष्ट्वा तत्र वेदाः प्रमाणम् इति वक्तव्यम् उत तत्र वेदाः प्रमाणानि इति वक्तव्यम्, अस्य निर्णयः करणीयः। इत्युक्ते यदि सर्वेषाम् अपि वेदानां समूहरूपेण ग्रहणं कृत्वा अयं समूहः एव जगतः प्रमाणं, नो चेत् जगति यत्किमपि विद्यते तस्य प्रमाणम् अस्मिन् समूहे वर्तते इति वक्तुमिच्छामश्चेत् तत्र एकवचनस्य प्रयोगः युक्ततरः भाति। तत्र वेदाः प्रमाणम् इति वाक्ये वेदानां समुदायस्य विवक्षा क्रियते, अतः एकवचनं स्वीकृतमस्ति। वेदसमुदायः प्रमाणत्वेन स्वीक्रियते इति अत्र आशयः। परन्तु प्रत्येकं वेदस्य विषये पृथग् रूपेण यदि अस्माभिः प्रामाण्यं दर्शनीयं तर्हि वेदाः प्रमाणानि इति बहुवचने प्रयोगः अपि साधुत्वं प्राप्नोति। अनेन प्रकारेण अत्र आदौ करणे प्रमाणं शब्दस्य एकम् उदाहरणं, तदनन्तरं भावे प्रमाणशब्दस्य एकम् उदाहरणम् अस्माभिः दृष्टं। कर्तृर्थे प्रयुक्तस्य प्रमाण इति शब्दस्य उदाहरणं नास्ति, परन्तु किञ्चित् शास्त्रविषयः तत्र उक्तः वर्तते। तत्र कर्तृर्थे प्रयुक्तः प्रमाण इति शब्दः विशेष्यनिघ्नः अस्ति। इत्युक्ते त्रिषु अपि लिङ्गेषु तस्य रूपाणि भवन्ति। देवदत्तः प्रमाणः, नोवर् इति आशयः। सीता प्रमाणी, तत् प्रमाणम् इति तस्य प्रयोगस्य उदाहरणानि। अत्र कः मुख्यः विषयः इति चेत् स्त्रीलिङ्गे प्रमाणी इति भवति। तत्र टिड्ढाण इत्यनेन नीप इति प्रत्ययः भवति। किमर्थमिति चेत् प्रमाणम् इत्यत्र ल्युट् इति टित् प्रत्ययः अस्ति। यत्र यत्र टित् प्रत्ययः अन्ते विद्यते तत्र तत्र टिड्ढाण इति सूत्रेण नीप् प्रत्ययस्य विधानं भवति। अतः प्रमाण प्लस् नीप् प्रमाणी इति स्त्रीलिङ्गे प्रयोगः सिद्ध्यति। सूत्रकारेण पाणिनिना अपि प्रमाणी इति शब्दः सूत्रे प्रयुक्तः अस्ति। 54116 अप् पूरणि प्रमाण्योः इत्यत्र प्रमाणी इति शब्दः साक्षात् सूत्रकारेण अपि प्रयुक्तः दृश्यते। परन्तु शाबरभाष्ये प्रमाणायां स्मृतौ इति कश्चन प्रयोगः दृश्यते। तत्र प्रमाण शब्दात् स्त्रीलिङ्गे प्रमाणा इति रूपं कृतमस्ति। वस्तुतस्तु प्रमाणी इति रूपं भवेत्, परन्तु तत्र शाबरभाष्ये प्रमाणा इति रूपं कृतमस्ति। वस्तुतस्तु एतद् अनुचितमेव। So the simple grammatical explanation is that this is, you can say arsha prayoga because it is in a shabara bhashya. Let's not call it inaccurate, let's call it arsha prayoga. अतः अयं पाणिनीय व्याकरणस्य रूपे मतेन
अनुचितः एव प्रयोगः, अपाणिनीयः एव प्रयोगः, परन्तु कथञ्चित् तस्य समाधानं वैयाकरणैः दीयते. So as I've been mentioning again and again, this is a favorite pastime of grammarians. If a scholar has used a certain prayoga, we stretch the limits of the grammar and try to justify it. अतः स्थितस्य गतिः चिन्तनीया इति न्यायेन वैयाकरणैः कथञ्चित् अस्य समाधानं दीयते. तत्र सर्वप्रथमं प्रमाणं करोति इत्यस्मिन् अर्थे प्रमाण इति शब्दात् तत् करोति तदाचष्टे इति णिच् प्रत्यये कृते तदनन्तरं प्रमाणी इति धातोः निर्माणं भवति. तस्मादग्रे सर्वधातुभ्यः अच् इत्यनेन अच् प्रत्यये कृते तत्र टाप् प्रत्यये कृते प्रमाणा इति शब्दः भवितुम् अर्हति. सो प्रमाणं करोति सा प्रमाणा इति अत्र वृत्तिः दीयते. नो चेत् प्रमाणम् इव आचरति, the one who behaves like the knower or like the truth इत्यस्मिन् अर्थे अपि प्रमाण इत्यस्मिन् शब्दात् क्विप् प्रत्यये कृते ततः अच् प्रत्यये कृते पुनरेकवारं टाप् प्रत्यये कृते प्रमाणा इति शब्दः भवितुम् अर्हति. कुत्रचित् केचन पण्डिताः प्रमाणं याति इत्यस्मिन् अर्थे प्रमाण इति उपपदात् अय इति धातोः क्विप् प्रत्यये कृते तदनन्तरं टाप् प्रत्यये कृते प्रमाणा इति रूपम् अपि साधयन्ति. वस्तुतः अत्र अस्याः प्रक्रियायाः किमपि साधुत्वं किमपि प्रमाणं न वर्तते. क्विप् प्रत्ययादनन्तरं न हि टाप् प्रत्ययस्य विधानं सम्भवति, किञ्च क्विप् प्रत्यये कृते तत्र तुगागमः अपि क्रियते. सो ऑल दिस लास्ट बुलेट इज ऑल हैंड वेविंग. अत्र वस्तुतः टाप् प्रत्ययस्य सूत्रमपि नास्ति. इन द प्रीवियस टू केसेस एकवारम् अच् प्रत्ययः विधीयते चेत् तत्र टाप् प्रत्ययस्य सूत्रमस्ति. अजाद्यतष्टाप् इत्यनेन तत्र टाप् प्रत्ययः अवश्यं सम्भवति. अतः the first two bullets, they are at least grammatically sensible. The third bullet is completely nonsense. प्रमाण इति उपपदात् अय इति धातोः क्विप् प्रत्यये टाप् इति प्रत्ययं कृत्वा प्रमाणा इति शब्दः कैश्चित् स्वीक्रियते, साध्यते, परन्तु तत्र टाप् विधायकं सूत्रं नास्ति. अपि तु क्विप् प्रत्यये परे लोपो व्योर्वलि इत्यनेन अय धातोः यकारस्य लोपे कृते तत्र ह्रस्वस्य पितिक्कुतित्तुक इति तुगागमः अपि प्राप्नोति. सो सम वेरी वियर्ड रूप विल बी फॉर्म्ड. परन्तु कथञ्चित् तत्सर्वं बहुलम् इति उक्त्वा तत्सर्वं त्यज्यते. कथञ्चित् तुगागमस्य अप्राप्तिः, कथञ्चित् टाप् प्रत्ययस्य प्राप्तिः इत्यस्य सर्वस्य निपातनं क्रियते. किमर्थम् एतत् सर्वं क्रियते? So why are the grammarians going all the way out of their normal path? इति चेत् तत्र एकः श्लोकः तैः प्रमाणरूपेण स्वीक्रियते. So that shloka itself gives the derivation of the word pramana using this technique. प्रमाणम अयते याति मूलभूतां श्रुतिं यतः क्विबन्तात् अयतेः तस्मात् प्रमाणा स्मृतिरुच्यते इति कश्चन प्रसिद्धः श्लोकः. अस्मिन् श्लोके किमुच्यते? क्विबन्तात् अयतेः, अय इति धातुः, तस्मात् क्विप् प्रत्ययः, तस्मात् कथञ्चित् प्रमाण इति शब्दः सिद्ध्यति इति स्मृतौ निर्देशः अस्ति. एकवारं स्मृतौ निर्देशः अस्ति इति उच्यते चेत् स्मृतिप्रामाण्यत्वात् अत्र अस्यापि शब्दस्य अनया पद्धत्या व्युत्पत्तिः वैयाकरणैः स्वीक्रियते. अनेन प्रकारेण अस्मिन् पाठे प्रमाण इति शब्दस्य त्रिषु भिन्नेषु सन्दर्भेषु भावे, कर्तरि तथा च करणे एतेषु त्रिषु सन्दर्भेषु व्युत्पत्तिः, अर्थविधानम्, उदाहरणं तथा च तदनन्तरं काचित् शास्त्रचर्चा अपि कृता अस्ति. अत्रैव भवतां पुस्तके विद्यमानः 28-अधिक-200तमः पाठः समाप्तः.
भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः नवविंशत्यधिकद्विशततमः पाठः तथा च त्रिंशदधिकद्विशततमः पाठः एतयोः द्वयोः अपि पाठयोः मिलित्वा अध्ययनं कुर्मः। एतयोः द्वयोः अपि पाठयोः पथ विपथ तथा च कापथ इति त्रयाणां शब्दानां विषये विस्तरेण चर्चा कृता अस्ति। Lots of Shastra Vishaya is being presented in these two chapters. तत्र सर्वप्रथमं पथिन् इति शब्दं पश्यामः। पथिन् इति शब्दः मार्गः इत्यस्मिन् अर्थे संस्कृते प्रयुज्यते। पन्थाः, पन्थानौ, पन्थानः इति तस्य रूपाणि सन्ति। तत्र पथिन् इति शब्दः कथं सिद्ध्यति इति चेत् पथे गतौ इति धातुः अस्मात् इमि इति प्रत्ययः उणादिसूत्रेण दीयते। अनेन पथिन् इति शब्दः सिद्ध्यति। पठन्ते अनेन इति पन्थाः इति तत्र व्युत्पत्तिः। पठन्ते इत्युक्ते गच्छन्ति, जनाः अनेन गच्छन्ति इत्युक्ते मार्गेण गच्छन्ति। अनेन प्रकारेण अत्र अस्य शब्दस्य व्युत्पत्तिः दीयते। कुत्रचित् पत पतने टु फॉल तस्यापि गतौ इति अर्थः अस्ति। पत अस्मात् धातोः इनि इत्येव प्रत्यये कृते तत्र उणादिसूत्रं तु भिन्नमस्ति, परन्तु प्रत्ययः सः एव। इनि इति प्रत्यये कृते कथञ्चित् तकारस्य थकारादेशे कृते अपि पथिन् इति शब्दः सिद्ध्यति। अत्रापि पतति अनेन, गच्छति अनेन इति पन्थाः इति अत्र व्युत्पत्तिः दीयते। अनेन प्रकारेण पथिन् इति शब्दः मार्गः इत्यस्मिन् अर्थे प्रयुक्तः अस्ति। अस्मिन्नेव अर्थे पथ इति अकारान्तपुल्लिङ्गशब्दः अपि भाषायां प्रयुक्तः दृश्यते। तत्र त्रिकाण्डशेषे वाटः, पथः च मार्गः च इति निर्देशः अस्ति। अस्य सिद्धिः कथम् इति चेत् पथे इत्येव धातुः अस्मात् धातोः नन्दिघ्रीपचादिभ्यो लुडिन्यचः नो चेत् सर्वधातुभ्यः अज् विधिः इत्यनेन अच इति प्रत्यये कृते पथ इति शब्दः सिद्ध्यति। अनेन प्रकारेण पथ इति अकारान्तपुल्लिङ्गः शब्दः मार्गः इत्यस्मिन् अर्थे, एवमेव पथिन् इति इन्नन्तः पुल्लिङ्गः शब्दः मार्गः इत्यस्मिन् अर्थे भाषायां पाठितः प्रयुक्तः दृश्यते। अस्य पथः इति शब्दस्य विषये इतोपि अग्रे विस्तरेण चर्चा अस्ति, परन्तु तस्मात् पूर्वं विपथ तथा कापथ इति द्वयोः शब्दयोः विषये किञ्चित् पश्यामः। So this whole lesson, it's going to take these three words, patha, vipatha and kapatha, and is going to do a lot of shastra charcha around them. Tatra asmabhi patha iti shabdah drishtah, idanim vipatha ityasya vishaye, kapatha ityasya च विषये पश्यामः। तत्र उभयोः अपि एतयोः शब्दयोः अर्थः समानः एव। A road that is not recommended, that is not the primary road, that is not favored, that is not selected is vipatha, virupaha margaha, नो चेत् विरुद्धः मार्गः, अस्मिन् अर्थे विपथ इति शब्दः। एवमेव कापथ इति शब्दः कुत्सितः मार्गः, the one that is not a primary choice, कुत्सितः मार्गः, अस्मिन् अर्थे कापथ इति शब्दः प्रयुज्यते। द्वौ अपि एतौ शब्दौ नपुंसकलिङ्गशब्दौ स्तः। एतयोः नपुंसकलिङ्गे प्रयोगः भवति। पूर्वम् अस्माभिः दृष्टौ पन्थाः इत्युक्ते पथिन् तथा च पथ इति उभयोः शब्दयोः पुल्लिङ्गे प्रयोगः अस्ति, परन्तु एतयोः शब्दयोः नपुंसकलिङ्गे प्रयोगः अस्ति। तत्र पश्यामः विपथ इति शब्दः कथं सिद्ध्यति इति चेत् विरूपः पन्थाः,
नो चेत् विरुद्धः पन्थाः इति कर्मधारय समासं कृत्वा वि इति पूर्वपदं पथिन् इति उत्तरपदं तत्र ऋक्पूरब्धूः पथामानक्षे इत्यनेन अ इति समासान्तप्रत्ययः भवति. समासान्तप्रत्यय is a special type of pratyaya that occurs at the end of a samasa. केषाञ्चन समस्तपदानां विषये सर्वेषां न. तर्हि अत्र सूत्रमस्ति. अतः वि प्लस पथिन् इत्यत्र अ इति समासान्तप्रत्ययः वि प्लस पथिन् प्लस अ इति स्थिते न स्तद्धितेति टिलोपः भवति. इन इत्यस्य लोपे कृते वि प्लस पथ प्लस अ विपथ इति शब्दः सिद्ध्यति. तत्र अपथं नपुंसकम् इति सूत्रमस्ति. मया अत्रापि तत् निर्दिष्टम्. अस्मिन् सूत्रे भाष्यकारेण पथः संख्याव्ययादेः इति किञ्चित् वार्तिकं पाठ्यते. अस्य वार्तिकस्य कः अर्थः इति चेत् यत्र अव्ययसंज्ञकः शब्दः पूर्वपदरूपेण तथा च पथ इति शब्दः उत्तरपदरूपेण अस्ति तत्र समस्तपदं नपुंसकलिङ्गे प्रयोक्तव्यम् इति आशयः. अत्र विपथ इत्यस्मिन् शब्दे वि इति प्रादिः तस्य अव्ययसंज्ञा भवति. अतः अव्ययं पूर्वपदरूपेण अत्र विद्यमानम् अस्ति. पथ इति शब्दः उत्तरपदरूपेण प्रयुज्यते. अतः अत्र विपथ इति शब्दस्य विषये पथः संख्याव्ययादेः इति वार्तिकेन नपुंसकलिङ्गम् एव प्रयुज्यते. अतः विपथम् इति रूपं भवति. एतानि विपथानि सन्ति, एतानि विपथानि दृश्यन्ते इति वाक्यप्रयोगः. These are the roads that are bent, crooked, not favored, and so on. अनेनैव प्रकारेण most of the derivation is same. कुत्सितः पन्थाः इत्यत्र कर्मधारय समासे कु प्लस पथिन् इति स्थिते तेनैव सूत्रेण अ इति समासान्तप्रत्ययः कु प्लस पथिन् प्लस अ इत्यत्र न स्तद्धिते. सेम स्टेप्स. न स्तद्धिते इति टिलोपे कृते कु प्लस पथ प्लस अ इत्यत्र कापथ्यक्षयोः इति सूत्रेण कु इत्यस्य का इति आदेशः भवति. एतादृशम् आदेशविधानम् अस्माभिः भाषापाकः द्वितीयः इत्यस्मिन् वर्गे दृष्टमस्ति. So I actually have the proof over here on the screen. So we had this class number 13, I guess, slide number 5. You should go back and check out if you don't remember. कु इत्यस्मात् अनन्तरं पथिन् इति शब्दः विद्यते चेत् कु इत्यस्य का इति आदेशः भवति. एतत् सर्वम् अस्माभिः तस्मिन् समये अधीतम्. इदमेव उदाहरणम् अस्माभिः दृष्टम्. कुत्सितः पन्थाः कु प्लस पथिन् कापथ इत्यत्र. This seems to be a typing mistake. This should be नपुंसकलिङ्ग as I am teaching right now. अतः अत्र कु प्लस पथिन् इत्यत्र का आदेशे कृते कापथ इति शब्दः सिद्ध्यति. पुनरेकवारं का नो चेत् कु इति अव्ययमस्ति. अतः तत्र पथः संख्याव्ययादेः इति वार्तिकेन अयं शब्दः नपुंसकलिङ्गे एव प्रयुज्यते. अतः कापथम् इति रूपम्. एतानि कापथानि दृश्यन्ते, एतानि कापथानि सन्ति इति वाक्यस्य उदाहरणम्. अनेन प्रकारेण अत्र प्रारम्भे, so this is all setting the stage. Main doubt or main problem is yet to be discussed. अत्र अस्माभिः किं दृष्टम्? पन्थाः इति एकः शब्दः, पथिन् इति प्रातिपदिकं, नो चेत् पथ इति अकारान्तः शब्दः. एतौ द्वौ शब्दौ पुल्लिङ्गे प्रयुज्येते. किञ्च विपथ कापथ इति द्वौ शब्दौ नपुंसकलिङ्गे प्रयुज्येते. इति स्थिते इदानीम् अमरकोशे व्यध्वो दुरध्वो विपथः कदध्वा कापथः समाः इति एका पङ्क्तिः वर्तते. मार्गः इत्यस्य सर्वाणि समानार्थकानि नामानि
सर्वेपि समानार्थकाः शब्दाः अत्र अस्यां पंक्तौ निर्दिष्टाः सन्ति। व्यध्वः, दुरध्वः, विपथः, कदध्वा, कापथः समाः। इत्यत्र विपथ इति शब्दः अस्ति, कापथ इति शब्दः अस्ति, परन्तु एतौ द्वौ शब्दौ पुल्लिङ्गे निर्दिष्टौ स्तः। अस्माभिः इदानीं विपथ तथा कापथ एतयोः नपुंसकलिङ्गे व्युत्पत्तिः दृष्टा। तत्र वार्तिकमपि अस्माभिः दृष्टं, तेन वार्तिकेन नपुंसकलिङ्गे एव प्रयोगः भवति इति अस्माभिः दृष्टं, परन्तु अत्र अमरकोशे पुल्लिङ्गे एतयोः शब्दयोः निर्देशः कृतः अस्ति। तर्हि पुल्लिङ्गे प्रयुक्तयोः विपथ कापथ शब्दयोः व्युत्पत्तिः कीदृशी इति चेत् तत्र तत्त्वबोधिन्याम् अस्मिन् विषये किञ्चित् विस्तरेण चिन्तनं कृतमस्ति। कथं तर्हि व्यध्वो दुरध्वो विपथः कदध्वा कापथः समाः अमरकोशस्य पंक्तौ अयं निर्देशः कथमस्ति इति चेत् प्रमादः एव अयम्। This is a mistake. This is the first point. प्रायेण सर्वैः बहुभिः वा वैयाकरणैः अत्र विपथं कापथम् इत्येव भवेत् इति चिन्तनं क्रियते। प्रमादाय एव अयम् इति बहवः वैयाकरणाः अत्र दोषः एव अस्ति, पुल्लिङ्गे एतौ शब्दौ नैव स्तः इति चिन्तनं कुर्वन्ति। परन्तु कथञ्चित् कैश्चन वैयाकरणैः अस्य पुल्लिङ्गशब्दस्य विपथ इत्यस्यापि कापथ इत्यस्यापि एतयोः पुल्लिङ्गशब्दयोः कथञ्चित् व्युत्पत्तिः दत्ता वर्तते। तत्र मनोरमायाम् इत्युक्ते प्रौढमनोरमायां पथ इत्यस्मात् धातोः पठति इति व्युत्पादितः पथ शब्दः अस्ति। अतः प्रारंभे सः किं वदति? पथ इति पुल्लिङ्गे यः शब्दः अस्ति। लेट अस एक्चुअली गो बैक एंड सी। अत्र विद्यमानः विपथ इति शब्दः तथा च कापथ इति शब्दः पथिन् इत्यस्मात् अस्माभिः लभ्यते। अत्र पथिन् इत्यस्मात् प्राप्तः विपथ तथा कापथ इति शब्दः नपुंसकलिङ्गे, परन्तु पथ इत्यस्मात् प्राप्तः विपथ तथा कापथ इति शब्दः पुल्लिङ्गे भवितुम् अर्हति इति तत्र प्रौढमनोरमायां निर्देशः कृतः अस्ति। अतः मनोरमायां तु पथे गतौ इत्यस्मात् आदौ पचाद्यचि पठति व्याप्नोति इति व्युत्पादितः पथ शब्दः अस्ति इति तेन निर्दिश्यते। So first he clarifies that there is a separate word called patha. तस्यैव अग्रे तेन अधिकं स्पष्टीकरणं दीयते। त्रिकाण्डशेषे किं वाक्यमस्ति? वाटः पथश्च मार्गः स्यात्। पथः मार्गः वाटः इति त्रिकाण्डशेषे निर्देशः अस्ति। अयं पथ शब्दः समासे यदा प्रयुज्यते, विरूपः पथः इति समासः यदा क्रियते, तदा अत्र पुंस्त्वं लभ्यते। तदा अत्र समासत्वात् पुल्लिङ्गनिर्देशः भवति। पथ शब्देन समासे पुंस्त्वम् उपपन्नम् इति तत्र प्रौढमनोरमायां निर्देशः अस्ति। सः एव अत्र तत्त्वबोधिन्याम् अपि उद्धृतः दृश्यते। विरूपः पथः इति निर्देशः क्रियते चेत् तत् वार्तिकम् अत्र प्रयोक्तुं न शक्यते। The vartika that we discussed, pathaha sankhyavyyadehe, idam vartikam panthaha इत्युक्ते पथिन् इत्यस्यैव शब्दस्य कृते अस्ति। अकारान्तः पुल्लिङ्गः पथ शब्दः, तस्य विषये अस्य वार्तिकस्य प्रयोगः न भवति। अतः अकारान्तः पुल्लिङ्गः पथ शब्दः इत्यनेन प्राप्तः विपथ इति शब्दः परवलिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन पथ शब्दसदृशः एव पुल्लिङ्गे प्रयुज्यते। अतः अत्र विरूपः पथः इति क्रियते चेत्
समासांत प्रत्ययः अपि न भवति, सो दैट अ इज आल्सो नॉट देयर, नपुंसकत्वम् अपि न भवति। अनेन प्रकारेण सरल रूपेण विपथ इति शब्दः पुल्लिङ्गे पथ इत्यस्मात् सिद्ध्यति। तर्हि का पथ इति शब्दस्य का कथा, हाउ इज का पथ टू बी डिराइव्ड, तत्र अस्माभिः काचित् क्लिष्टता दृश्यते। तत् कथमिति चेत् कापथ्यक्षयोः अस्मिन् सूत्रे अपि पथिन् इति निर्देशः अस्ति। अतः कु प्लस पथिन् इति स्थिते कु इत्यस्य का इति आदेशे कृते का पथ इति भवति। कु प्लस पथ इत्यत्र कुत्सितः पथः इत्यस्मिन् अर्थे कु इत्यस्य का आदेशः नैव सम्भवति। अतः तत्र का पथः इति शब्दः नैव भवितुम् अर्हति इति तत्र कश्चन क्लेशः अस्माभिः अनुभूयते। So that is what he explained over here. कुत्सितः पथः इति स्थिते कु इत्यस्य का आदेशः नैव सम्भवति। तत् सूत्रं पथिन् शब्दविशिष्टमस्ति, तस्य पथ शब्दस्य विषये प्रयोगः न सम्भवति। अतः अत्र अनेन प्रकारेण विग्रहः क्रियते चेत् कुपथ इत्येव अन्तिमः शब्दः भवेत्। अस्माभिः का पथः इति शब्दः इष्यते। अतः अत्र कुत्सितः पथः इति विग्रहः न स्वीक्रियते, अपितु ईषत् पथः। This is also explained in the same presentation in Bhashapaka 2 on the immediate next slide. ईषद् अर्थे कु शब्दः, ईषद् इत्युक्ते किंचिद् इत्यस्मिन् अर्थे अपि कु शब्दः यत्र प्रयुज्यते तत्र सर्वेषु अपि उत्तरपदेषु कु इत्यस्य का इति आदेशः भवति ईषदर्थे इति तत्र सूत्रम्। अतः ईषद् पथः अर्थः तादृशः एव। ईषत् पथः इत्युक्ते अ रोड दैट इज वेरी लेस फ्रीक्वेंटली यूज्ड, रेयरली यूज्ड। किमर्थं रेयरली यूज्ड? It is usually not recommended, it might have problems, it is not properly created and so on. अतः ईषत् पथः इति विग्रहः स्वीक्रियते। अस्मिन् विग्रहे ईषदर्थे इति सूत्रेण कु इत्यस्य का आदेशे कृते का पथ इति शब्दः सिद्ध्यति। अनेन प्रकारेण का पथ इति शब्दः अपि पथ इति अकारान्तात् शब्दात् साधयितुं शक्यते। तत्र कुत्सितः पथः इति विग्रहः न दातव्यः, अपितु ईषत् पथः इति विग्रहः दातव्यः। ईषद् इत्यस्यैव कुत्सितः कुत्सायाम् इति अत्र तात्पर्यार्थः ग्रहीतव्यः इति सर्वम् अत्र आशयः तत्त्वबोधिन्यां निर्दिष्टः अस्ति। पठामः। न चैवं विपथसिद्धौ अपि कापथः न स्यात् कादेशस्य दुर्लभत्वादिति वाच्यम्। So he is saying that if you use kutsitah pathaha, ku cannot be converted to ka. Etadrisham chintanam mastu kimartham ईषत् पथः इति विग्रहः तत्र स्वीकर्तुं शक्यते। न चैवं विपथसिद्धौ अपि का पथः न स्यात् कादेशस्य दुर्लभत्वादिति वाच्यम्। ईषदर्थे च इति तत्सम्भवात् कुत्सायां, slight change of the meaning, not much, कुत्सायाम् अर्थतः पर्यवसानादिति स्थितम्। The language is pretty complex, परन्तु अर्थः अत्र यथा मया निर्दिष्टः तथैव अस्ति। विपथः इत्यत्र तु विरूपः पथः इति निर्देशः भवितुमर्हति। का पथः इत्यत्र ईषद् पथः इति किञ्चित् भिन्नरूपेण अर्थः स्वीक्रियते। एतदेव सर्वं विवरणम् अमरकोशस्य सुधाव्याख्याने अपि कृतमस्ति। So the line is in the Amarkosha and it has been justified in the Sudha Vyakhya, exactly the same thing. So vipathaha ityatra viruddhaha panthaha iti na vaktavyam. Viruddhaha panthaha pathim iti shabdaha tatra prayujyate chet napumsakalinge prayogaha bhavet. Ataha viruddhaha pathaha iti vigrahitavyam. That is the description for vipatha. Kapatha ityatra खुगति प्रादयः इति समासः
तत्र ईषदर्थे इति कादेशः. सो कुत्सितः पथः इति तत्र न क्रियते, ईषत् पथः इति क्रियते, परन्तु कुत्सितः पथः इत्येव अर्थः. कापथ्यक्षयोः इति कादेशः यदि क्रियते तर्हि नपुंसकलिङ्गे कापथम् इति प्रयोगः भवति. अत्र अस्माभिः कापथः इति पुल्लिङ्गे प्रयोगः इष्यते, अतः तत्र ईषदर्थे ईषदर्थे इति कादेशः क्रियते. ईषत्पथः इति तत्र विग्रहः अस्माभिः स्वीकर्तव्यः. अनेन प्रकारेण अत्र अमरकोशस्य सुधाव्याख्याने अपि वर्णनं कृतमस्ति. अयम पुल्लिङ्गवाची विपथशब्दः कापथशब्दः च भिन्नेषु कोशेषु अपि उक्तः अस्ति. So in the last section of Sudha Vyakhya, the references from other koshas have also been given. कापथः कुत्सितपथे इति मेदिन्याम् उच्यते. विपथः कापथः व्यध्वः इति वैजयन्ती कोशे अस्ति. सत्पथस्तु सुपन्थाः व्यध्वौ विपथ कापथौ रभसे अस्ति. अनेन प्रकारेण बहुषु स्थलेषु पथ इति पुल्लिङ्गः शब्दः, तस्य आधारेण विपथ तथा च कापथ इति पुल्लिङ्गौ एव शब्दौ निर्मितौ स्वीकृतौ भाषायां प्रयुक्तौ च स्तः. एतत् सर्वम् उक्त्वा तदनन्तरम् अस्माकं पाठे माधवीयधातुवृत्तौ पथ इति शब्दस्य विषये यत्किमपि चिन्तनं सायणाचार्येण कृतमस्ति तस्य किञ्चित् विवरणं दीयते. So in Madhaviya Dhatu Vritti, in the discussion of Pata verb, the author Sayanacharya, he discusses this case of Patha in significant details. तत्र बहूनां पंडितानां भिन्नानि मतानि तेन प्रदर्शितानि सन्ति. अन्ते सः विपथ इति शब्दः, कापथ इति शब्दः, नो चेत् पथ इति पुल्लिङ्गः शब्दः भाषायां नास्ति एव इति स्वस्य चिन्तनमपि उपस्थापयति. So he discusses various pros and cons, but his final conclusion is that all these words are incorrect. पथः इति शब्दः अपि नास्ति, विपथः इति शब्दः अपि नास्ति, नपुंसकलिङ्गे अस्ति, पुल्लिङ्गे नास्ति. कापथ इति शब्दः पुल्लिङ्गे नास्ति इति सर्वं तेन अन्ते स्वमतं प्रकटितं प्रकाशितम् अस्ति. तस्य अपि किञ्चित् चिन्तनम् अस्माकं पुस्तके कृतमस्ति, तत् पश्यामः. So that's a huge description, but only bits and pieces are present in our book. So I have only copy pasted the same things from the original book. पश्यामः. तत्र विपथं तथा कापथम् इति नपुंसकलिङ्गशब्दयोः साधुत्वं तेन आदौ उच्यते. So he is going to later on say पुल्लिङ्गे तादृशः प्रयोगः नास्ति, परन्तु तस्मात् पूर्वं नपुंसकलिङ्गे प्रयोगः अस्ति इति तेन स्पष्टीक्रियते. कुगतिप्रादयः इति तत्पुरुषः, कापथ्यक्षयोः इति पथ्यक्षयोरुत्तरपदयोः कुशब्दस्य का आदेशः, समासमात्रे अकारः, नस्तद्धिते टिलोपः, पथसङ्ख्याव्ययादेः इति नपुंसकत्वम्. Exactly the same thing that we discussed earlier. तदनन्तरं सः किं वदति? यत् तु उक्तम् अस्ति अकारान्तः पथशब्दः. अस्माभिः पूर्वमपि दृष्टम्, अकारान्तः पथशब्दः कश्चन अस्ति, तत् पथो विभाषा इति सूत्रविरुद्धम्. किं तेन अत्र स्पष्टीक्रियते? पथ इति अकारान्तः शब्दः नैव भवितुमर्हति. एतादृशः शब्दः यदि स्यात् तर्हि अष्टाध्याय्यां विद्यमानं पथो विभाषा इति सूत्रं व्यर्थं स्यात्. Panini has composed a sutram called Patho Vibhasha. This sutram itself is a proof of the fact that Patha iti akaranta pullinga shabdaha nasti iti tatra सायणाचार्येण निर्दिष्टमस्ति. पथो विभाषा इति सूत्रस्य कः अर्थः इति एकवाक्येन पश्यामः. अनेन सूत्रेण किमुच्यते? पथिन् इति शब्दः यदि उत्तरपदरूपेण विद्यते तर्हि तत्र नय तत्पुरुष शब्दात्
समासान्त प्रत्ययः विकल्पेन भवति। अतः न पन्थाः इति यदि अस्माभिः समासः कर्तव्यः तर्हि तत्र अ इति प्रत्ययः, अ इस् द समासान्त प्रत्यय, तस्य विकल्पेन विधानं भवति। इफ a pratyaya is added, pathin gets converted to patha. If a pratyaya is not added, pathin remains as it is. पथो विभाषा इत्यनेन अ इति प्रत्ययः विकल्पेन विधीयते इति निर्देशः भवति। एतदुक्त्वा सायणाचार्येण अत्र किमुच्यते? If there is a separate word called patha in Sanskrit language, then na pathaha apathaha was a simple derivation for apatha. Why was it required to start with pathin and then give the samasanta pratyaya a and then cause apatha? Patha shabdasya nay samasena apatha iti, pathin shabdasya nay samasena apathin iti. So two different words, the nay samasa on each of them will give each result. अपथिन इत्यस्य कृते पथिन इत्यस्य नय समासः, अपथ इत्यस्य कृते पथ इत्यस्य नय समासः। पथिन इत्यस्य नय समासं कृत्वा तत्र अ इति समासान्त प्रत्ययस्य विधानं किमर्थम् आवश्यकम् इति प्रश्ने कृते तेन किमुच्यते? पथो विभाषा इति सूत्रं यत् पाणिनिना कृतमस्ति तद् सूत्रमेव ज्ञापकं यत् पथ इति शब्दः एव संस्कृतभाषायां न विद्यते। तादृशः शब्दः यदि अस्ति, यदि स्यात्, तर्हि तेन एव अपथम् इति सिद्ध्यति। सूत्रस्य किं प्रयोजनम्? अतः एतं सूत्रं प्रमाणरूपेण स्वीकृत्य तेन पथः इति शब्दः नास्ति इति उक्तमस्ति। अग्रे अपि सः किञ्चित् उक्त्वा स्पष्टीकरोति, पथः पन्थाश्च मार्गः स्यात् इति त्रिकाण्डशेषे यत्किमपि उक्तं तत्सर्वं दोषाय। So he uses a sutram of Ashtadhyayi as a jnapaka and says that based on this sutram, patha akaranta pullinga word cannot really exist. तस्माद् अग्रे अपि तेन किञ्चित् उक्तमस्ति, तत्र अमरसिंहस्य इत्युक्ते अमरकोशस्य एका पङ्क्तिः तेन अनुचितरूपेण उद्धृता वर्तते। सो तत्र माधवीयधातुवृत्तौ कः निर्देशः लभ्यते? पथः संख्याव्ययात् परः इति यद् अमरसिंहेन नपुंसकत्वम् उक्तम्. So he says exact this line, pathaha. So the word is in the pullinga, but he says Amarasingha uses a napumsakalinga. So most likely this is a writing error on the part of author. Author in the sense Sayanacharya. In the Madhaviya Dhatu Vritti, the sentence appears pathaha sankhyavyayat paraha iti amarasihena napumsakatva muktam. Now there is no napumsakatvam in this sentence. Pathaha is pullinga. So when he quotes a sentence with a pullinga word, why does he say napumsakatvam muktam? So the footnote also says the same thing. Amarasihena kva napumsakatva muktam iti vidvamsaha eva pramanam. God only knows why he quotes a sentence with a pullinga word and says napumsakalinga muktam. So this kind of blunder or this kind of typing mistake, it has been quoted in your book, so I also mentioned it over here. परन्तु तत्र अस्मिन्नेव सन्दर्भे अग्रे विपथः नो चेत् कापथः इति शब्दयोः विषये तेन उक्तमस्ति। अत्र सः किं वदति, एंड दिस इज वेरी इंटरेस्टिंग, अत्र सः किं वदति, यदि पथः इति पुल्लिङ्गः शब्दः अस्ति तर्हि अस्माभिः पूर्वमेव अस्य स्पष्टीकरणम्, अस्य व्युत्पत्तिः दृष्टा। परन्तु यदि पथः इति पुल्लिङ्गः शब्दः नास्ति तर्हि कथम् अत्र विपथ कापथयोः पुंस्त्वम्? तर्हि तत्र तेन कस्यचित् अन्यस्य मतम् अत्र प्रदर्शितमस्ति। सो तत्र इदं व्याख्येयम् इत्युक्ते somebody else has actually told this. अस्ति अन्यः अकारान्तः पथिपर्यायः पथ शब्दः अर्धर्चादि पाठात् उभयलिङ्गः. There is a sutram called
अर्धर्चाः पुंसि च अस्मिन् सूत्रे तेषां शब्दानां परिगणनं कृतमस्ति ये शब्दाः पुल्लिङ्गे अपि भवन्ति नपुंसकलिङ्गे अपि भवन्ति. So ardharchadayah are the words which are in the masculine as well as in the neuter form. Ardharchadayah shabdaah pullinge napumsakalinge cha santi. अस्मिन् अर्धर्चादिगणे पथ इति शब्दः अस्ति इति बहूनां मतम् इति तेन अत्र उच्यते. सो अनेके पंडिताः किं वदन्ति, पथ इति शब्दः पुल्लिङ्गे नास्ति परन्तु अर्धर्चादिगणे अस्ति, तस्मात् तस्य उभयलिङ्गत्वं स्वीक्रियते, तर्हि तत्र समासात् तस्य पुंस्त्वं भवति. अतः विपथकापथौ पुं नपुंसके इति सुभृतिचन्द्रादीनां निर्देशः अस्ति. So he is basically collecting opinions of various people. He says some people say vipatha and kapatha are both in pullinga and napumsakalinga, and the way to justify it is to take a patha word which is in pullinga and in napumsakalinga present in the ardharchadi gana. Pathitascha kandasheshe, so in the trikandashesha pathaha panthaha margaha iti tatra sankalitam asti. So there is a pullinga nirdesha. Shakya Muni, the Shakya Muni has a completely different opinion. Shakya Munehe matena kim asti? संख्याव्ययाभ्यां परस्य पथशब्दस्यैव पुंस्त्वं भवति. अनेन प्रकारेण भिन्नानि मतानि तेन अत्र संकलितानि सन्ति. So this fourth number paragraph, it actually occurs much earlier in Madhavya Dhatu Vritti. So he first collects all these opinions and then he says, I don't agree with any of them. Mama matena pathaha iti shabdaha nasti. तदनुषंगेन विपथ कापथ इति पुल्लिंगे अपि शब्दाः न भवितुम् अर्हन्ति. अतः माधवीय धातुवृत्तौ पुल्लिंगः पथशब्दः नैव विद्यते इति निर्दिष्टमस्ति. अन्येषु स्थलेषु तु पुल्लिंगः पथशब्दः अस्ति इत्येव निर्देशः, परन्तु माधवीय धातुवृत्तौ पुल्लिंगः पथशब्दः न विद्यते इति निर्देशः. तथापि प्रायेण वैयाकरणैः अकारान्तः पथशब्दः अवश्यं स्वीक्रियते, सः एव अत्र उचितः मार्गः इति भाषापाकपुस्तके अस्मिन् लेखे अन्ते निर्णयः अपि दत्तः अस्ति. तर्हि तत्र अन्ते शिष्टानां किं मतमिति चेत् पथशब्दः पुल्लिङ्गे स्वीक्रियते चेदपि न दोषः, किञ्च तस्य स्वीकारः तस्य ग्रहणम् आवश्यकम् एव वर्तते इति तत्र शिष्टैः कृतः निर्णयः अस्ति. अत्रैव भवतां पुस्तके विद्यमानस्य 29,200 पाठस्य एवमेव च 30,200 पाठस्य अध्ययनं समाप्तम्. तत्र कश्चन प्रश्नः अस्ति, शाबरभाष्यम् इत्युक्ते किम्? शाबरभाष्यम् is the bhashyam on the Mimamsa Sutras. So Mimamsa Sutrani santi. Mimamsa is one of the 6 darshanas. So Nyaya, Vaisheshika, Yoga, Sankhya, Mimamsa and Vedanta. So out of this, the Mimamsa Sutras, the bhashyam on that is called Shabarabhashyam. There is a question, is Ardharchadi Gana is Akruti Gana? Ardharchadi is not mentioned as an Akruti Gana. Okay. So the point with this Akruti Ganas is that more and more advanced grammar you study, you will come across more and more examples where Ganas which are not Akruti Ganas technically are being considered as Akruti Ganas. So one typical example that we have seen in our course is Nandigrahi Pachadibhyo Luninyachaha. In that sutram, only the Pachadi Gana is the Akruti Gana technically. Nandyadi Gana is not Akruti Gana, Grahyadi Gana is not Akruti Gana, but we have seen both these Ganas being treated like Akruti Ganas for derivation of various words. So more and more you study, you understand that this line between Akruti Gana and Pariganita Gana is very faint, and scholars tend to make lots of Ganas as Akruti Ganas even if they are not Akruti Ganas. So technically, probably this was too much, but Ardharchadi is not an Akruti Gana as per the Gana Patha.